चिटिमल गोत्रोत्तमस्य सेटिमल गोत्रोत्तमस्य आदिलक्ष्मीनामस्य वैमाल गोत्रोत्तमस्य वेंकटेश्वरनामस्य तत्ते रामसुलक्ष्मीनामस्य वैमाल गोत्रोत्तमस्य चिरंजीवनामस्य तत्ते सुलक्ष्मीनामस्य नामले गोत्रोत्तमस्य कृष्णमूर्तिनामस्य तत्ते सुलक्ष्मीनामस्य आकाश गोत्रोत्तमस्य श्रीवासनामस्य तत्ते कल्याणनामस्य नागल गोत्रोत्तमस्य वेंकटरमणनामस्य तत्ते उमादेवनामस्य ओम गोत्रोत्तमस्य प्रदेशनामस्य तत्ते सुजातनामस्य तरंजीव गोत्रोत्तमस्य वेंकटरामराजनामस्य तत्ते समेतस्य तरंजीव गोत्रोत्तमस्य सुब्रह्मण्यनामस्य तत्ते समेतस्य पूर्वाण गोत्रोत्तमस्य संगमनामस्य पूर्वा सूर्य सर्वोत्तमस्य सर्वनामस्य तरति महालक्ष्मीनामस्य मार्गणे गोत्रोत्तमस्य माहेश्वरनामस्य तरति ईश्वरनामस्य पैरवाल गोत्रोत्तमस्य सुब्रह्मण्यनामस्य तत्ते नागबालनामस्य नागगोत्रोत्तमस्य प्रसादनामस्य तरति भवानामस्य नागगोत्रोत्तमस्य कल्याणनामस्य तत्ते लक्ष्मीनामस्य वेजलगोत्रोत्तमस्य श्रीनामस्य तत्ते लक्ष्मीश्वरनामस्य पैरवाल गोत्रोत्तमस्य जयकुमारनामस्य तत्ते श्रीनामस्य तत्ते अनुषादेवनामस्य काजलनामस्य तत्ते पूर्णनामस्य तरंजीव गोत्रोत्तमस्य लक्ष्मीनरसिंहराजनामस्य तत्ते लक्ष्मीनामस्य विष्णुगोत्रोत्तमस्य शांतराजनामस्य तत्ते श्वेतानामस्य कौंडिन्य गोत्रोत्तमस्य वेंकटनरसिंहराजनामस्य तत्ते सीतारत्नामस्य प्रेमाल गोत्रोत्तमस्य गणराजनामस्य तत्ते नागलोकनामस्य प्रेमाल गोत्रोत्तमस्य रामानामस्य तत्ते तरति गायत्रीनामस्य प्रज्ञान ब्रह्मगोत्रोत्तमस्य सोमलिंगेश्वरनामस्य तत्ते श्रीवाणीनामस्य तरंजीव गोत्रोत्तमस्य गंगासुब्रह्मण्यनामस्य तत्ते रामलक्ष्मणामस्य तरंजीव गोत्रोत्तमस्य सूर्यनारायणनामस्य तत्ते अनुसूयनामस्य परिवार गोत्रोत्तमस्य श्रीवासनामस्य तत्ते शारदानामस्य वेंकट गोत्रोत्तमस्य नागेश्वरनामस्य तत्ते पुष्पादनामस्य तरंजीव गोत्रोत्तमस्य पांडुरंगराजनामस्य तत्ते अनुराधनामस्य पुनर्गसर गोत्रोत्तमस्य कालीवर प्रसादनामस्य तत्ते कनकदुर्गनामस्य नागल गोत्रोत्तमस्य कुमारनामस्य धर्मस्य अपल्लायनामस्य तत्ते ज्योतिनामस्य परिवार गोत्रोत्तमस्य लक्ष्मीकुमारेश्वरामस्य तत्ते शैलजनामस्य तरंजीव गोत्रोत्तमस्य वेंकट सूर्यभास्करराजनामस्य तत्ते प्रवेणनामस्य तरंजीव गोत्रोत्तमस्य वेंकटरामराजनामस्य तत्ते सरस्वतीनामस्य तरंजीव गोत्रोत्तमस्य अप्पल वेंकट सूर्यनारायण रामचंद्रराजनामस्य तरति वेंकटलक्ष्मीनामस्य विष्णुगोत्रोत्तमस्य सुब्रह्मण्य श्रीहराजनामस्य तत्ते सीतालक्ष्मीनामस्य विष्णुगोत्रोत्तमस्य वेंकटरामराजनामस्य तत्ते वेंकटलक्ष्मीनामस्य विष्णुगोत्रोत्तमस्य जनकरामराजनामस्य तत्ते जानकीलक्ष्मीनामस्य परिवार गोत्रोत्तमस्य सूर्यभावनामस्य धर्मवती सीतालक्ष्मीनामस्य परिवार गोत्रोत्तमस्य श्रीराजबाबुनामस्य धर्मवती मीनाक्षी देवनामस्य वेचलगोत्रोत्तमस्य श्रीनिवासनामस्य तत्ते श्रीवल्लनामस्य वेचलगोत्रोत्तमस्य नरेशनामस्य धर्मवती दुर्गाभवनामस्य वेगळ गोत्रोत्तमस्य श्रीनिवासनामस्य धर्मवती चिट्टमहाल वेगळ गोत्रोत्तमस्य श्रीनिवासनामस्य वेचलगोत्रोत्तमस्य वेंकट श्रीनिवासनामस्य तत्ते समेतस्य विष्णुगोत्रोत्तमस्य नागेश्वरनारायणनामस्य धर्मवती नागवेंकटलक्ष्मीनामस्य काशीगोत्रोत्तमस्य रामकृष्णनामस्य तत्ते अश्विनामस्य रजतगोत्रोत्तमस्य गोपालकृष्णनामस्य तत्ते भद्रनामस्य वेगळगोत्रोत्तमस्य रामकृष्णनामस्य वेगळगोत्रोत्तमस्य रामकृष्णनामस्य तत्ते कोलेश्वरनामस्य वेगळगोत्रोत्तमस्य बालकृष्णनामस्य तत्ते ललितनामस्य मार्गण्डगोत्रोत्तमस्य सूर्यनारायणनामस्य धनजीवगोत्रोत्तमस्य नरसिंहस्वामिनामस्य देवकी सत्यनामस्य मणिनामस्य परिवारगोत्रोत्तमस्य नगरनामस्य तत्ते वाराणस्य गोत्रोत्तमस्य रामनामस्य तत्ते ईश्वरनामस्य नामगोत्रोत्तमस्य अयमनामस्य तत्ते जयलक्ष्मीनामस्य परिवारगोत्रोत्तमस्य वेंकटसत्यनारायणनामस्य तत्ते वेंकटरामलक्ष्मीनामस्य परिवारगोत्रोत्तमस्य वेंकटरमणनामस्य तत्ते विदुषनामस्य परिवारगोत्रोत्तमस्य मधुवानामस्य तत्ते साराधनामस्य परिवारगोत्रोत्तमस्य नारायणनामस्य तत्ते देवीश्वरनामस्य परिवारगोत्रोत्तमस्य रामलिंगेश्वरनामस्य धर्मवती सुवर्णनामस्य परिवारगोत्रोत्तमस्य वेंकटसुब्रह्मण्यनामस्य तत्ते सरिजनामस्य परिवारगोत्रोत्तमस्य सुब्रह्मण्यनामस्य तत्ते विजयेश्वरनामस्य तत्ते विजयनामस्य परिवारगोत्रोत्तमस्य रामांजनेयनामस्य तत्ते जयरामनामस्य रघुगोत्रोत्तमस्य वेंकटनामस्य तत्ते लक्ष्मीनामस्य रघुगोत्रोत्तमस्य गंगावेंकटेश्वरनामस्य तत्ते वेंकटेश्वरनामस्य पुरं राजश्रीगोत्रोत्तमस्य श्रीनिवासनामस्य तत्ते ईश्वरनामस्य परिवारगोत्रोत्तमस्य रघुनामस्य तत्ते नागेश्वरनामस्य पुत्रगोत्रोत्तमस्य श्रीनिवासनामस्य वेचलगोत्रोत्तमस्य
सुभद्रामेस्य यजनगोत्रस्य अभिनयनामेस्य सत्यावस्त्रनामे सौदामनामेस्य रघुगोत्रस्य धर्मगोत्रनामेस्य दक्षिणामेस्य काशगोत्रस्य लक्ष्मणनामेस्य रामेश्वरामेस्य मणिपालगोत्रस्य मणिकृष्णनामेस्य मानवनामेस्य दुर्गामगोत्रस्य श्री वैभवगोत्रस्य गोपीदेवनामेस्य मेधनगोत्रस्य वेंकटेश्वरनामेस्य रत्ने वीरवेंकट सत्यनारायणनामेस्य धर्मभक्ति समेतस्य यजनगोत्रस्य श्रीनिवासनामेस्य रत्ने वेंकटलक्ष्मीनामेस्य यजनगोत्रस्य रामकृष्णनामेस्य रत्ने लक्ष्मीवेंकट पद्मावनामेस्य रेदेस्य कौण्डिन्यगोत्रस्य रामलिंगराजनामेस्य धरती झांसी लक्ष्मीनामेस्य उत्कालगोत्रस्य राममूर्तिनामेस्य धरती कालगोत्रस्य रामनामेस्य धरती भवानीनामेस्य कालगोत्रस्य अपलायनामेस्य धरती राजेश्वरनामेस्य धनंजयगोत्रस्य ईश्वरराजनामेस्य कौण्डिन्यगोत्रस्य श्रीनिवासराजनामेस्य कौण्डिन्यगोत्रस्य श्यामलनामेस्य कौण्डिन्यगोत्रस्य रामराजनामेस्य रामारामनामेस्य धर्मदेवीनामेस्य रामगोत्रस्य अभिनायनामेस्य दत्ति लक्ष्मीनामेस्य काशगोत्रस्य नागकृष्णनामेस्य वेंकटप्रवीणकुमारनामेस्य दत्ति महीजनामेस्य మ్యారేజ్ ఇక నీకు చదవాలి ఇక స్వామి అంటే చదివమ్మ అన్నావు కదా మరి అన్నావు కదా నువ్వు ఇంకో 200 ఇంకో 200 मृत्युंजयाय सर्वेश्वराय सर्वदाय विशालक्ष्मण जलगुल गंगा पुष्पे भुजां पार्वतीवती हर हर महादेव शंभो शंकर गंगाधरलिंगे संपूर्णानुग्रह शुभम जयम तावत्रय निवृत्ति द्वारा आयुष्याभि वृद्ध्यर्थ देवता प्रीत्यर्थम श्री गंगा भगवान नियत बिल्वार्चनञ्च पार्वत्याः भगवाम्बा देव्याः ललिता सहस्र नामभिः कुंकुम पूजाञ्च रुद्र करिष्यमाणः आदौ निर्विघ्न प्रारंभ परिसम अवाप्त्यर्थं श्री महागणाधिपति पूजां करिष्ये अलस्य विष्णु कंठे रुद्रस्तव सुतः मूले लक्ष्मी जो देवश्यापो योगश्यापो देवता आभो पूजा चतुर्भिक्षेका మీరు తెచ్చుకున్న పూజాద్రవ్యాలను నీళ్ళు తరండి పశువుకి వేసిన మీరు తరండి మీ శిరస్సు మీద తరండి మీ పిల్లల మీద తరండి దేవమహాత్మా విమోక్ష్య దేవం ఆత్మగణాధిపతయ నమః ప్రాణప్రతిష్ఠా బ్రహ్మోర్త సుమహోర్తస్తు ఓం అసమేతే పునరస్మాస చక్షుప్రకారమిహిరో దేహి భోగం లోకస్య సూర్యవచ్చందవదే ప్రయా
पाहि समन्तात् आनन्दमयस्तु ब्रह्ममयः प्रत्यक्षं ब्रह्मासि सर्वं जगदिदं तत्त्वो जायते सर्वं जगदिदं तैलमేష్యते भूमिरापो नलो निलो नभः वैकुण्ठत्रयातीतः प्रज्ञात्रयातीतः पौर्णित्यत्रयात्मकः ब्रह्मात्मौ विष्णुस्तौ रुद्रस्तमिन्द्रस्तौ अग्निस्तौ वायुस्तौ सूर्यस्तं चन्द्रमास्तं ब्रह्मभूर्भुवः सुवरो अनुस्मारः परतरः कालेन रुद्धं गकारः पूर्वरूपम् अनुस्मारश्चान्यरूपम् आदस्सन्धानम् शैहागणेः विद्या गायत्री छन्दः ॐ गणपतये नमः वाक्काय कर्मभिः व्यापारैः रहसि प्रकाशे च ज्ञानतः अज्ञानतश्च मया कृत चिरकाल समस्तदोष निवारणार्थं मम अस्मिन् ग्रामे अस्मिन् राष्ट्रे अस्मिन् देशे क्षामडान्दुभय सर्पभय सकल प्राकृतिक भय निवारणार्थं स्वामिनः प्रीत्यर्थं आरुणकेतुक महादेवता प्रीतये रुद्र होम शुभ समये आदौ आचार्य ब्रह्म ऋत्विक वरणं करिष्ये नमस्ताम्राय सतताम्राय चारुणाय रुणाय च ताम्राय ताम्राय चारुणाय रुणाय रुणाय च चारुणाय च चारुणाय रुणाय च नमो नमश्चारुणाय रुणाय च नमः नमश्च नमः शङ्काय शङ्काय नमश्च नमः शङ्काय नमः शङ्काय पशुपतये च पशुपतये पशुपतये च नमो नमश्च पशुपतये पशुपतये च नमः पशुपतय इति पशुपतये नमो नमश्च च नम उग्राय उग्राय नमश्च च नम उग्राय उग्रायोग्राय नमो नम उग्राय च चोग्राय नमो नम उग्राय च उग्राय च चोग्राय उग्राय च भीमाय भीमाय चोग्राय उग्राय च भीमाय भीमाय च नमः नमो नमश्च च नमो अग्रे वधाय अग्रे अग्रे वधाय अग्रे वधाय वृक्षेभ्यो वृक्षेभ्यो नमो नमो वृक्षेभ्यो हरिभ्यो हरिभ्यो वृक्षे नमो नमो वृक्षेभ्यो हरिभ्यो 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 सर्वलोभेभ्यः आरभ्रभ्रमजातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनापि भवे भवस्वाहाय नमः सर्वविद्यानामीश्वर सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्माधिपो वेस्तुदाधिपो यज्ञगुणेनहं परतरं यत्रिमां Namaha
Yeah.